శ్రీ మహాగణాధిపత నమ భక్తి సూత్రం ఛానల్కి స్వాగతం ఈరోజు దక్షిణామూర్తి అష్టోత్తర శతనామావళి గురించి తెలుసుకుందాం ఓం శ్రీ మహాగణాధిపత నమ ఓం విద్యారూపిణే నమ నమః నమ శుద్ధ జ్ఞానినే నమః ఓం పినాకృతే నమ నమః ఓం रत्नमौलये नमः ॐ जटाधराय नमः ॐ गङ्गाधराय नमः ॐ अचलवासिने नमः ॐ महाज्ञानिने नमः ॐ समाधिकृते नमः ॐ अप्रमेयाय नमः ॐ योगनिधये नमः ॐ तारकाय नमः ॐ भक्तवत्सलाय नमः ॐ ब्रह्मरूपिणे नमः ॐ जगद्व्यापिने नमः ॐ विष्णुमूर्तये नमः ॐ पुरातनाय नमः ॐ उवाहाय नमः ॐ चर्मवाससे नमः ॐ पीताम्बरविभूषणाय नमः ॐ मोक्षदायिने नमः ॐ मोक्षनिधये नमः ॐ अन्धकारये नमः ॐ जगत्पतये नमः ॐ विद्याधारिणे नमः ॐ शुक्लतनवे नमः ॐ विद्यादायिने नमः ॐ गणाधिपाय नमः ॐ प्रौढापस्मृतिसंहर्त्रे नमः ॐ शशिमौलये नमः ॐ महास्वनाय नमः ॐ सामप्रियाय नमः ॐ अव्ययाय नमः ॐ साधवे नमः ॐ सर्ववेदैरलङ्कृताय नमः ॐ हस्ते वह्निधराय नमः ॐ श्रीमते मृगधारिणे नमः ॐ वशङ्कराय नमः ॐ यज्ञनाथाय नमः ॐ क्रतुध्वंसिने नमः ॐ यज्ञभोक्त्रे नमः ॐ यमान्तकाय नमः ॐ भक्तानुग्रहमूर्तये नमः ॐ भक्तसेव्याय नमः ॐ वृषध्वजाय नमः ॐ भस्मद्धूलितसर्वाङ्गाय नमः ॐ अक्षमालाधराय नमः ॐ महते नमः ॐ त्रयीमूर्तये नमः ॐ परब्रह्मणे नमः ॐ नागराजैरलङ्कृताय नमः ॐ शान्तरूपाय महाज्ञानिने नमः ॐ सर्वलोकविभूषणाय नमः ॐ अर्धनारीश्वराय नमः ॐ देवाय नमः ॐ मुनिसेव्याय नमः ॐ सुरोत्तमाय नमः ॐ व्याख्यानदेवाय नमः ॐ भगवते नमः ॐ रविचन्द्राग्निलोचनाय नमः ॐ जगद्गुरवे नमः ॐ महादेवाय नमः ॐ महानन्दपरायणाय नमः ॐ जटाधारिणे नमः ॐ महायोगिने नमः ॐ ज्ञानमालैरलङ्कृताय नमः ॐ व्योमगङ्गाजलस्थानाय नमः ॐ विशुद्धाय नमः ॐ यतये नमः ॐ तत्त्वमूर्तये नमः ॐ महायोगिने नमः ॐ महासारस्वतप्रदाय नमः ॐ व्योममूर्तये नमः ॐ भक्तानामिष्टाय नमः ॐ कामफलप्रदाय नमः ॐ परमूर्तये नमः ॐ चित्स्वरूपिणे नमः ॐ तेजोमूर्तये नमः ॐ अनामयाय नमः ॐ वेदवेदाङ्गतत्त्वज्ञाय नमः ॐ चतुष्षष्टिकलानिधये नमः ॐ भवरोगभयद्भंसिने नमः ॐ भक्तानामभयप्रदाय नमः ॐ नीलग्रीवाय नमः ॐ ललाटाक्षाय नमः ॐ गजचर्मिणे नमः ॐ गतिप्रदाय नमः ॐ अरागिणे नमः ॐ कामदाय नमः ॐ तपस्विने नमः ॐ विष्णुवल्लभाय नमः ॐ ब्रह्मचारिणे नमः ॐ सन्न्यासिने नमः ॐ गृहस्थाश्रमकारणाय नमः ॐ दान्ताय नमः ॐ शमवतां श्रेष्ठाय नमः ॐ सत्यरूपाय नमः ॐ दया परायनमा होम योग पट्टा भिरामा वीणाधारिणे होम बीना विचेतनाय नमा होम मतिप्रज्ञासुधाधारिणे यनमा होम मति प्रज्ञासुधा धारिने नमा होम मुद्रा पुस्तका धारणा यनमा होम व्यथा आलाद पिशाचोगर आक्षेसोग विनाशना यनमा विनिहंत्रे नमा होम सूर्यश्वरा यनमा इति श्रीदक्षिणामूर्ति अष्टोत्तरशतनामावलिः ॐ शान्तिः